ஸ்ரீ குருபியோ நமக அனைவருக்கும் நமஸ்காரம் இன்று தர்மராஜ தசமி இந்த தினத்தில் அனைவரும் தர்மராஜரை மனதில் தியானித்து இந்த யமஸ்துதி சொல்லவோ அல்லது கேட்கவோ செய்தால் நீண்ட ஆயுள் நோயற்ற வாழ்க்கை அமைதியான நிலையான திடமான மனம் மேலும் முன்னோரின் ஆசிகள் கிடைக்கும் நாம் இதுவரை செய்த பாபங்களும் சாபங்களும் விலகும் நம்ம ஸ்தோத்திரத்தை பார்க்கலாம் ஸ்ரீ யமஸ்துதி धर्मराज धर्मराजनमस्तेस्तु साक्षात् धर्मस्वरूपिणे धर्मिष्टशान्तरूपाय सत्यरूप नमो नमः यमाय मृत्यवेतुभ्यं कालाय च नमो नमः सूर्यपुत्र नमस्तेस्तु सर्वभूतक्षयाय ते साधूनां पितृतुल्याय वचनामृतदायिने कटकाङ्कितकेयूरहारनूपुरधारिणी दूरादेव सतो दृष्ट्वा दुराचाराद्य विप्लुतान् अर्चते गन्धपुष्पाद्यैः प्रत्युत्थानास मध्यस्थाय नमस्तुभ्यं तत्त्वज्ञाय नमो नमः दधते निज सर्वस्वं साधूनां समदर्शिनां नमस्तुभ्यं वेदवेदान्तवेदिने सत्कृतस्संकृतं पूर्वं जातं पातेय सर्वलोकान् गच्छत क्षिप्रम् इति संप्रियवादिने नमस्ते पितृरूपाय भक्तानामभयङ्कर कमलाकान्तभक्ताय कमलोदरचक्षुषि कमलोद्भवभव्याय कमलाभासकत्विषि नमोलावण्यनिदये कारुण्यवचनालय पापिनां घोररूपाय गर्जते दुर्जनाग्रतः दंष्टाकरालभ्रुकुटी भीषणाननते नमः ऊर्ध्वरोम्णे महारोम्णे दीर्घरोम्णे नमो नमः घण्टारवमहाचण्ड कालदण्डाय चण्डिने दण्ड्यान् दण्डयते नित्यम् उग्रदण्डाय ते नमः कोदण्डकालदण्डासी दंद परश्वदवरायुधान् दारिणे मारिने लोकान् पुण्यराशिस्वरूपिणे ग्रहणी सर्वलोकानां जागरूकाधिकारिणि दिव्यज्ञानप्रशस्ताय समस्ताङ्गाय ते नमः समस्तलोकवन्द्याय समस्तस्तोत्ररूपिणी कालाम्बुद महावृषभवाहन महा कल्पानल महा ज्वलल्लोचन ते नमः भयङ्कराय पापानाम् अभयाय सुधर्मिणां द्रवत्सुधांशु सम्पूर्ण चन्द्रास्याय नमो नमः प्रलयाम्बुद भीषयित्रेह दर्शिने गोभ्यां करुण्यपूर्णाभ्यां पश्यते सुकृतात्मनां य तत्त्वरूपाय तत्त्वदृष्टे नमो नमः अतीव गर्जत्प्रलयाम्बुदध्वनि प्रमूर्छिताशेषगन्तराय चिन्दीति बिन्दीति च चूर्णते सतो वीक्ष्य विभो नमस्ते कराळकायातिकठोरवाचा पापिष्टसङ्गम् वृषभीषयित्रे ज्वलद्युगान्तोद्यम बाडवाग्नि समोध्वरोम्णे परपीडकानाम् विषोल्बणाभीषणकृष्णसर्पदण्डाभिगातागिविमोहयित्रे साधुमित्राय ते शश्वन्मित्पुत्राय ते नमः शान्तगात्राय शान्तानां मेरुगोत्रसमञ्जसे पूजामात्रातितुष्टाय भक्ताभीष्टप्रदायिने क्षिपिविष्ट नमस्ते स्तु नमस्ते परमेष्टिने वाचा प्रीणयते साधून् पूज्यान् पूजयते नमः प्रदात्रे साधु संलोकम् अपहर्त्रे सताम् वयम् धर्मशास्त्रस्वरूपाय न्यायशास्त्रार्थ चक्षुषे वृकोदर नमस्तुभ्यं यमुनासोदराय च यमाय धर्मराजाय मृत्यवेचान्तकाय च वैवस्वताय कालाय सर्वभूतक्षयाय च औदुम्बराय दध्नाय नीलाय परमेष्टिने वृकोदराय चित्राय चित्रगुप्ताय ते नमः भूयो भूयो नमस्तुभ्यं भक्तरक्षगते नमः इति संपूर्णं श्री श्रीगुरुभ्यो नमः